किं पद्धतिं वा? इदानीमेव भोजनं समाप्तम्। अवशिष्टकार्यं करोमि। पुत्रस्य दातः अत्रैव बहिर्भ्रमति। प्रतिवेशिना मातुलेन सह वा? आम्। शृणु वत्स, भोजनं कृतं वा त्वया? आम्, अवनो भोजनम्। किं भुक्तमद्य? त्यजाम्बविषयमेव प्रतिवारं किं खादितं, कदा खादितं, कथं खादितम् इति प्रतिवारम् एतादृशः प्रश्नः प्रष्टव्यः वा? भोजनात् अन्यदपि कार्याणि सन्ति विश्वेऽस्मिन्। त्वं तु सर्वदा गृहकार्येषु व्यापृतासि एव। चिन्ता अस्ति रे तव वत्स। अत एव। अदमेति नाम वा, क्षम्यतां। परं मम चिन्ता न कार्या। अत्र सर्वं समीचीनमेव। अस्तु, स्थापयामि इदानीं। पितरः सह अनन्तरं सम्भाषयामः। भवतु, स्थापयामि। आज प्रत्येक देशवासी से एक और समर्थन मांगता हूं। ये है जनता कर्फ्यू। जनता कर्फ्यू यानी जनता के लिए, जनता द्वारा खुद पर लगाया गया कर्फ्यू। इस रविवार यानी 2 दिन के बाद 22 मार्च रविवार को सुबह 7 बजे से रात 9 बजे तक सभी देशवासियों को जनता कर्फ्यू का पालन करना है। इस जनता कर्फ्यू के दरमियान कोई भी नागरिक घरों से बाहर न निकले, न सड़क पे जाएं, न मोहल्ले में या सोसाइटी में इकट्ठे हो, अपने घरों में ही रहें। हाँ, जो आवश्यक सेवाओं से जुड़े हुए हैं आमां तदेव करोमि। आम्, अद्य भवति।
अद्य कार्यालयं नासीदेव। नासीत्, परं गृहे एव उपविश्य कार्यं करणीयमासीत्। कथमासीत् भवज्जनसञ्चारावरोधनस्य अनुभवः? मम कृते तु सर्वाणि दिनानि समानानि एव, नान्यत् किञ्चित्। प्रतिदिनमेव गृहकार्याणि समाप्य गृहसेटभागं गत्वा तालिकावादनं कृतमस्माभिः। नूतनमेव आसीत् एषः अनुभवः। आम्। सायङ्कालप्रसङ्गस्य चित्रवाणी निर्मिता आवयोः, प्रेषयामि अहम्। अरे वाह, अवश्यं प्रेषय। मातः, प्रतिमासम् एकदिनं सर्वं क्रीतं भवति चेत् कियत् आनन्दकरं भवेत्। सर्वेपि स्वपरिवारेण सह गृहे स्थास्यन्ति, स्वस्य कृते समयं च कल्पयिष्यन्ति। आम्, परं मम कृते तु गृहकार्याणि सन्ति एव। दुग्धं तु स्थापितमासीत् चुलिकोपरि। अस्तु, स्थापयामि इदानीम्। एकदिनस्य एव आसीत् सञ्चारावरोधः, पुनः श्वः कार्यालयं गन्तव्यमेव। अस्तु, बृहत् बहिर्विहारः नियन्त्रितः एव अस्तु। अयं विषाणुः भयङ्करः, संसर्गेण प्रसरति सः। त्वमेव पितरं सम्यक् ज्ञापय। आत्मानं रक्ष पुत्र। आं, स्थापयामि इदानीम्। अस्तु। हरि ओम् अम्ब। कुशलोऽसि न वा? कार्यालयस्तु इदानीं कीलितः स्यात्। ह्यदिने उक्तमासीत् खलु? आपणानि अपि सर्वाणि कीलितानि। इदानीं भोजनस्य का व्यवस्था? पाकं तु न जानासि त्वम्। ब्रेड्, बिस्किट्स्, नूडल्स् इत्यादि वस्तूनि आनीतानि मया। तदेव खादामि। कथम् उदरभरणं भवति तेन तव? त्वं तु अयि मातः, गृहस्वामिना सह मम वार्ता जाता। भोजनं प्रेषयिष्यति सः प्रतिदिनं। भोजनस्य व्यवस्था भवति एव कुतश्चित्। अम्ब, एकं वदामि वा? भोजनस्य व्यवस्था न तावती कठिना। आं वत्स, सत्यम् उक्तं त्वया। पुत्र, शक्यं चेत् गृहम् आगच्छ। गृहे उपविश्य एव कार्यं करणीयं चेत् अत्रैव आगत्य कार्यं कुरु। न शक्यमिदम् अम्ब। अत्रापि सन्ति सर्वाः सुविधाः। तर्हि तत्र का समस्या? अस्तु तर्हि, अवधानं देयं स्वरक्षणे। भोज्यपदार्थविषये सावधानं भव। अस्तु, अहं स्थापयामि। आं, भवत्यामपि स्वरक्षणं कर्तव्यम्। अस्तु। आम् अनुज्ञां प्राप्य सर्वकारेण शीघ्रमेव प्रस्थिताः ते। न जाने, गृहस्वामी अवदत् तालबन्धनस्य समाप्ति अनन्तरमेव प्रायः प्रत्यागच्छामः इति। गृहस्वामिना गृहरक्षणस्य दायित्वं मय्येव स्यापितम्। भोजनसामग्री परिपूर्णा अस्ति अत्र, किमपि करोमि एव। आम्, निधयेन। किमस्ति तत्र दुष्करम्? किम् अम्ब, नैतदिदं कठिनं, सरलं सर्वं। चिन्ता मा कुरु, सर्वं सम्यक् निभालयामि अहम्। कथमसि त्वं वत्स? मा पृच्छ अम्ब, दयनीया अवस्था अस्ति तव पुत्रस्य। किम् अभवत्?
जालपुटके उक्तविधि अनुसारं सर्वं कृत्वापि कथं तण्डलः दग्धाः भवन्ति इति न जाने। दुग्धं कथं प्रतिदिनं नश्यति इति स परमेश्वर एव जानाति। दिने द्विवारं मार्जनं कृत्वापि कुतः आगच्छति अवकरः इति अवगन्तुमेव न पारयामि। उर्णनाभस्य जालकानि प्रतिदिनं निष्कासयामि, परं कथं ते पुनः पुनः रचयन्ति न जाने। गृहमार्जनसमये जलं पतितं भूमौ कथञ्चित् पतनात् रक्षितः अस्मि अहं। नष्टकार्याणि दृष्ट्वा क्रोधः सञ्जायते। अरे अरे शांतो भव, वदात् किं भोक्तुमिच्छसि त्वम्? यत्किञ्चित् भोक्तुं शक्नोमि। आम्। कुलावेति भक्तविशेषमिच्छसि वा? नहि तद्विषये श्रोतुमपि न इच्छामि। गत 4 दिवसेषु तदैव दग्धभक्तं भक्षितं मया। अत्र प्रथुकं दृश्यते, तदैव करोमि। वदतु पाकविधिम्। इदानीं पात्रस्य आवरणम् उपसार्य चमसं किञ्चित् आरोढय। सावधानं पुत्र। कार्यसिद्धिर्जाता। इदानीं स्वादं पश्य। शनैः पुत्र, उष्णं स्यात् तत्। अतीव रुचिकरम्। सरलमस्ति नु? इदानीं शान्तमनसा आस्वादं स्वीकुरु, अनन्तरं वार्तालापं कुरु। किं रे समी? न किमपि। किमप्यस्ति एव, तव स्वरेण एव जानामि अहं। वद, किम् अभवत्? समीचीनं न कृतं त्वया। अतीव अयोग्यम् अभवत् इदं। समीचीनं? किं कृतं मया? किम् अयोग्यम्? गृहप्रबन्धनम् एतावत् कठिनम् इति न कदापि ज्ञापितं त्वया। वत्स, कियत् सरलम् इदं गृहकार्यम् इत्येव सदैव चिन्तितं मया। परमद्य स्वयं पाकं कृत्वा भोजनं कियत् दुष्करम् इति ज्ञातं मया। उदरभरणार्थं वृत्तिरावश्यकी एव, परं धनार्जनेन न प्राप्नोति सर्वं सुखं। यदर्जितं धनं तस्य व्यवस्थापि कल्पनीया। परिवारसौरभ्याय यतनीयं सर्वदा। अम्ब, उच्चशिक्षया धनार्जनस्य सामर्थ्यं तु निर्मापितम् अस्मासु भवद्भिः, परन्तु उत्तमरीत्या जीवनं कथं यापनीयम् इति न शिक्षितम्। त्वं प्रातः कालादारभ्य रात्रौ निद्रासमयपर्यन्तं गृहकार्येषु व्याघ्रा आसीः, परं न कदापि गृहकार्येषु साहाय्यार्थमुक्तम्। यदि एतादृशः कालः नागच्छति तर्हि न अहं कदापि अवगन्तुं शक्नोमि। एतावत् कष्टमपि न अनुभूतं स्यान्मया। कथं त्वं सर्वाणि कार्याणि कस्यापि साहाय्यं विना, अपेक्षां विना च करोषि? वत्स समीर, क्षम्यताम् अम्ब, क्षम्यताम्। दुर्लक्षितं तव महत्कार्यम् एतावत् पर्यन्तम्। अस्तु तर्हि